अथ नानाचारस्थलम् अस्य ज्ञानसमाचार अस्य ज्ञानसमाचारो योगिनः सर्वदेहिना योगिनः सर्वदेहिना नानाचारो यदुक्तोऽयम् ज्ञानाचारो यदुक्त चारः स कथ्यते ज्ञानाचारः स कथ्यते शिवाद्वैतपरं ज्ञानम् शिवाद्वैतपरं ज्ञानम् ज्ञानमित्युच्यते बुधैः ज्ञानमित्युच्यते बुधैः सिद्धेन वाप्यसिद्धेन सिद्धेन वाप्यसिद्धेन फलम् ज्ञानान्तरेण किम् फलं ज्ञानान्तरेण किम् निर्मलं हि शिवज्ञानम् निर्मलं हि शिवज्ञानम् निःश्रेयसकरम् परम् निःश्रेयसकरं परम् रागद्वेषादिकलुषम् रागद्वेषादिकलुषम् भूयस्संस्कृतिकारणम् भूयसंस्कृतिकारणम् परिपूर्णम् महात्मा पूर्णम् महाज्ञानम् परतत्त्व प्रकाशकम् परतत्त्व प्रकाशकम् अवलम्ब्य प्रवृतोय अवलम्ब्य नानाचारः नाना स उच्यते नानाचारः स उच्यते निर्विकल्पे परे धामि निर्विकल्पे परे धामि निष्कले शिवनामनि निष्कले शिवनामनि ज्ञानेन योजयेत् सर्वं ज्ञानेन सर्वम् चारी प्रकीर्तितःचारी प्रकीर्तितः ज्ञानम् मुक्तिप्रदम् प्राप्या ज्ञानम् मुक्तिप्रदम् प्राप्या गुरुदृष्टि प्रसादतः गुरुदृष्टि प्रसादतः कः कुर्यात् कर्म कार्पण्ये कः कुर्यात् कर्म कार्पण्ये वाञ्छां संसार वाञ्छां संसारवर्धने कर्म ज्ञानाग्निना दग्धम् कर्म ज्ञानाग्निना दग्धम् न प्ररोहेत् कथञ्चन न प्ररोहेत् कथञ्चन यदाहुः संस्कृतेर्मूलम् यदाहुः संस्कृतेर्मूलम् प्रवाहानुगतं बुधाः प्रवाहानुगतं बुधाः नाने सदा ज्ञानिनः कर्म सङ्कल्पा ज्ञानिनः कर्म सङ्कल्पा भवन्ति किल निष्फलाः भवन्ति किल निष्फलाः शुद्ध च रे शुद्ध शुद्धभावो विवेकी ज्योतिः पश्यन् सर्वतश्चैवमेकम् ज्योतिः पश्यन् सर्वतश्चैवमेकम् पश्यन नानध्वस्तप्राकृतात्मप्रपञ्चः स्त्रप्राकृतात्मप्रपञ्चः जीवन्मुक्तश्चेष्टयोगी जीवन्मुक्तश्चेष्टते दिव्ययोगी, दिव्ययोगी। इति नानाचारस्थलम् ओ ॐ तत्सदिति ॐ तत्सदिति श्रीशिवगीतेषु श्रीशिवगीतेषु सिद्धान्तागमेषु सिद्धान्तागमेषु शिवाद्वैतविद्याय शिवाद्वैतविद्यायाम् शिवयोगशास्त्रे शिवयोगशास्त्रे श्रीरेणुकागस्त्यसंवादे श्रीरेणुकाकस्य संवादे वीरशैव धर्म निर्णये वीरशैव धर्म निर्णये शिवाचार्य विरचिते श्रीशिवयोगी शिवाचार्य विरचिते श्रीसिद्धान्तशिखामण श्रीसिद्धान्तशिखामणौ सिद्धान्त शिखामणौ लिङ्गस्थलान्तर्गत माहेश्वर क्रियागमस्थलादि क्रियागमस्थलादि नवविधस्थल प्रसङ्गो नाम नवविधस्थल नाम षोडशः परिच्छेदः षोडशः परिच्छेदः